ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयं षड्विंशतितमं दशकं गजेन्द्रमोक्षवर्णनम्। इन्द्रद्युम्न पाण्ड्यखण्डाधिराजग त्वद्भक्तात्मा चन्दनाद्रौ कदाचित् त्वत्सेवायां मग्नधीरालुलोके नैवाकस्त्यं प्राप्तमादित्यकामं कुम्भोद्भूतिः सम्भृतक्रोधभारः तब्धात्मा त्वं स्वस्ति भूयं भजेति शप्त्वा तैनं प्रत्यगात्सोऽपि लेभे हस्तीन्द्रत्वं त्वत्समित्स्मृतिव्यक्तिधन्यं दुग्धाम्बोधेर्मध्यभाजि क्रीडन् चैले पोयौ वशाभिः सर्वान् जन्तूनत्यवर्तिष्ठ शक्त्या त्वद्भक्तानां कुत्र नोत्कर्षलाभः स्वेन स्थेम्ना दिव्यदेशस्त्व शक्त्या सोऽयं खेदान प्रजानन् कदाचित् शैलप्रान्ते घर्मतान्तः युद्धैः साधन् त्वत्प्रणुनोभिरेमे हुहुस्तावद्देवलस्यापि शापात् ग्राहीभूतस्तज्जले वर्तमानः जग्राहैनं हस्तिनं पाददेशे शान्त्यर्थं हि श्रान्तिदोषि स्वकानां त्वत्सेवाया वैभवात् दुर्निरोधं युध्यन्तं तौ वत्सराणां सहस्रं प्राप्ते काले त्वत्पदैगाग्र्यै सिद्ध्यै नक्रा क्रान्दं हस्तिवर्यौ व्यधास्त्वम् आर्तिव्यक्तप्राक्तनज्ञानभक्तिः शुण्डो क्षिप्तैः पुण्डरीकैः समर्चन् पूर्वाभ्यस्तं निर्विशेषात्मनिष्ठं स्तोत्रं श्रेष्ठं सोन्वगादित् परात्मन् श्रुत्वा स्तोत्रं निर्गुणस्थं समस्तं ब्रह्मेशाद्यैर्नाकमित्यप्रयाते सर्वात्मा त्वं भूरि कारुण्यवेगात् दाक्ष्यारूढः प्रेक्षितो भूः पुरस्तात् हस्तीन्द्रं तं हस्तपद्मेन धृत्वा चक्रेण तवन् नक्रवर्यव्यधारीः गन्धर्वेऽस्मिन् मुक्तशापे सहस्ते त्वत्सारूप्यं प्राप्य देदीप्यते स्म एतत् वृत्तं त्वाञ्च माञ्च प्रगेयः गायेत् सोऽयं भूयसे श्रेयसे स्यात् इत्युक्तवैनन्तेन शार्दं गतस्त्वं दिश्यौ विष्णो पाहि वातालयेश इति श्रीमन्नारायणीये गजेन्द्रमोक्षवर्णनं नाम षट्विंशतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ सप्तविंशतितमं दशकं क्षीराब्धिमथने कूर्मावतारवर्णनम् दुर्वासासुरवनिताप्तदिव्यमाल्यं शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते शशापशक्रं काक्षान्तिस्त्वदितरदेवदां शजानां शाने प्रतितजरेत निर्जेन्द्रे सुरजितेषु निष्प्रभेषु शर्वाध्या कमलजमेत्य सर्वदेवाः निर्वाणप्रभव समं भवन्तमापुः ब्रह्मात्यैस्तुतमहिमा चिरन्तदानीं
प्रादुष्यन् वरदपुरः परेण दाम्ना के देवादिचकुलैर्विधाय सन्धिं पीयूषं परिमततेति पर्यशास्त्वम् सन्धानं कृतवती तानवै सुरौघे मन्थानं नयति मदेन मन्दरात्रिं भ्रष्टेऽस्मिन् पदरमिवोत्वगन् खगेन्द्रे सत्यस्त्वौ विनिहितवान् भयः पयोधौ आधाय त्रुमत वासुकिवरत्रां पार्थोधौ विनिहित सर्वबीजजाले प्राब्धे मथन विधौ सुरासुरैस्तैः व्याजात्वं भुजगमुखे करो सुरारेन् शुब्धाद्रौ शुभिद जलोदरे तदानीं दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु वितिततमेषु तत्प्रियैषी प्राणैषी कमटतनुं कठोरभृष्ठां वज्रादिस्थिरधर कर्परेण विष्णु विस्तारात् परिगतलक्षयोजनेन अम्भोधे गुहरगतेन वर्ष्मणा त्वं निर्मग्नं क्षितिधरनाथ मुन्निनेत्थ उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेतुर्दृढमिह सम्मदेन सर्वे आविश्य द्वितय गणेऽपि सर्पराजे वैवश्यं परिशमयन् न बिभृधस्तान् उद्धाम भ्रमण जवोन्नमद्गिरीन्द्रन्यस्तकैस्त्रतरहस्तपङ्कजन् त्वाम् अभ्रान्ते विधिगिरिशादय प्रमोदात् उद्भ्रान्तानुनुवुरुपात पुष्पवर्षाः दैत्यौघे भुजगमुखानिलेन तप्ते तेनैव त्रिदशकुलेऽपि किञ्चिदार्ते कारुण्यात् तव किल देववारिवाहाः प्रावर्षन्नमरगणान् दैत्यसङ्घान् उद्भ्राम्यद् बहुतिमिनक्रचक्रवाले तत्राब्धौ चिरमथितेऽपि निर्विकारे येगस्त्वं करयुगकृष्टसर्पराजग सम्राजन् पवनपुरेश पाहि रोगात् इति श्रीमन्नारायणीये क्षीराब्धिमथने कूर्मावतारवर्णनं नाम सप्तविंशतितमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीये अमृतमथने अष्टाविंशतितमं दशकम् अमृतमथने कालकूटात्युत्पत्तिवर्णनं लक्ष्मीस्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं च गरलं तरलानलं पुरस्तात् जलधेरुद्विजगालकालकूटम् अमरस्तुतिवादमोदनिघ्नः गिरिशस्तन्निपपौ भवत्प्रियार्थं विमतत्सु सुरासुरेषु जाता सुरभिस्तां ऋषिशून्यधास्त्रिधामन् हयरत्नमभूदधे भरत्नं त्युतुरुश्चाप्सरसुरेषु तानि जगदीश भवत्परा तदानीं कमनीया कमला बभूव देवी अमलामवलोक्य या विलोलः सकलो विस्पृहयां बभूव लोकः त्वयि तत्तहृदे तदैव देव्यै त्रिदशेन्द्रो मणिपीठिकाव्यतारेत् सकलोपहृदाभिषेचनीयैः
ऋषयस्तां श्रुतिगीर्भिरभ्यषिञ्चन् अभिषेकजलानुपादिमुग्धत्वदपाङ्गैर्भूषिताङ्गवल्लीं मणिकुण्डलपीतचेलहारप्रमुखैस्तामराधयोन्वभूषन् वरणस्रजमातभृङ्गनादा ददती सा कुचकुम्भ मन्दयाना पदसिञ्जितमञ्जुनूपुरा त्वां कलितौ व्रीलविलासमाससाद गिरिशद्रुहिणादि सर्वदेवान् गुणभाजोऽप्यविमुक्तदोषलेशान् अवमृश्य सदैव सर्वरम्ये निहिता त्वय्यनयापि दिव्यमाला उरसा तरसा ममानितैनां भुवनानां जननीमनन्यभावां त्वदुरो विलसद्दधिक्षणश्रीपरिवृष्ट्या परिपुष्टमास विश्वम् अधिमोहनविभ्रमा तदानीं मदयन्ती खलु वारुणी निरागात् तमसः पदवीमदास्त्वमेनामधिसम्माननयामकासुरेभ्यः तरुणां पुदसुन्दरस्तदा त्वं ननु धन्वन्तरिरुत्थितोऽम्बुराशेः अमृतं कलशे वगन्कराभ्याम् अखिलात्तिं हरमारुतालयेश इति श्रीमन्नारायणीये अमृतमथने कालकूटात्युत्पत्तिवर्णनम् लक्ष्मीस्वयंवरवर्णनम् अमृतोत्पत्तिवर्णनं चेति 28तमं दशकं समाप्तम्। अथ श्रीमन्नारायणीये 39तमं दशकं देवानाम् अमृतोत्पलपत्तिप्रकारवर्णनम् उद्गच्छतस्तव करादमृतं हरत्सु दैत्येषु तान् शरणाननुनीय देवान् सद्यस्तिरोदधितदेव भवत्प्रभावात् उद्यत्स्वयुत्य कलहादिदिजा बभूवुः श्यामां रुचापि वयसापि तनुं तदानीं प्राप्तोऽसि तुङ्गकुचमण्डलभङ्गुरान् त्वं पीयूषकुम्भकलहं परिमुच्य सर्वे तृष्णाकुलाः प्रत्ययुस्त्वद्रोजकुम्भे का त्वं मृगाक्षि बिभजस्व सुधामिमामिध्यारूढरागविवशा नभियाचतो मून् विश्वस्य ते मयि गतं कुलटास्मि दैत्याः इत्यालपन्नपि वसितानदानीः मोदात् सुधा कलशमेषु तदत्सु सात्वं दुश्चेष्टितं मम सहत्वमिति ब्रुवाण पङ्क्तिप्रभेदविनिवेशितदेवदैत्याः लीलाविलासगतिभिः समदा सुधान्ताम् अस्मास्वीयं प्रणयिनीत्यसुरेषु तेषु जोषं स्थितेष्वथ समाप्य सुधां सुरेषु त्वं भक्तलोकवशको निजरूपमेत्य स्वर्भानुमर्धपरिपीत सुधौ व्यलावीः त्वत्सुधाहरणयोग्यफलं परेषु दत्त्वा गते त्वयि सुरैः खलु ते व्यगृह्णन् घोरेतमुच्यति रणे बलिदैत्यमाया व्यामोहिते सुरगणे त्वमिहाविरासीः त्वं कालनेमि मतमालिमुखान् जगन्त शक्रो जगान बलिजम्भवलान् सपाकान् शुष्काद्रदुष्करवधेन मुचौ चलूने फेनेन नारदगिराण्यरुणो रणन्त्वम्
योषा वपुर्दनुजमोह मोहनमाहितन्ते श्रुत्वा विलोकनकुतूहलवान् मगेशः भूतैः समं गिरिजया च गतः पदन्ते स्तुत्वा प्रवीदभिमतं त्वमथोतिरोधाः आरामसीमनि च कन्दुकगाधलीलालोलायमाननयनाङ्कमनीं त्वामेष वीक्ष्य विगलत्वसनां मनोभूवेगादनङ्गरिपुरङ्गसमालिलिङ्ग भूयोऽपि वितृतवदिमुपधाव्य देवः वीर्यप्रमोक्ष विगसत् परमार्थबोधः त्वन्मानितस्तव महत्त्वमुवाच देव्यै तत्तादृशस्त्वमववात निकेतनाते इति श्रीमन्नारायणीये देवानाममृतोत्पलपत्ति प्रकारवर्णनं नाम 39तमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन् नमस्ते। नारायणाखिल गुरो भगवन् नमस्ते। अथ श्रीमन्नारायणीयं 30तमं दशकं वामनावतारवर्णनं शक्रेण संयति हतोऽपि बलिर्महात्मा शुक्रेण जीविततनुक्रदुवर्धितोष्मा विक्रान्तिमान् भयनिलीनसुरान् त्रिलोकी चक्रे वशे सतव चक्रमुखादभीतः पुत्रातिदर्शनवशाददितिर्विषण्णा तङ्काश्यपन् निजपतिं शरणं प्रपन्ना त्वत्पूजनं ददुदितं हि पयोव्रताख्यं सा त्वादशाहमचरत्वयि भक्तिपूर्णा तस्यावधौ त्वयि निलीनमतेरमुष्याः श्यामश्चतुर्भुज वपु स्वयमाविरासीः नम्राञ्च तामिह भवत्तनयो भवेयं गोप्यं मदीक्षणमिति प्रलपन्नयासीः त्वं काश्यपे तपसि सन्निधत्तदानीं प्राप्तोऽसि गर्भमदिते प्रणुतो विधात्रा प्रासूत च प्रकटवैष्णव दिव्यरूपं साद्वादशी श्रवणपुण्यदिने भवन्तं पुण्याश्रमन्तमभिवर्षति पुष्पवर्षैः हर्षाकुले सुरकुले कृततूर्यघोषे पध्वाञ्चलिं जय जयेति नुत पितृभ्यां त्वं तत्क्षणे पटुतमौ वटुरूपमाधाः तावत् प्रजापतिमुखैरुपनीयमौञ्जीदण्डाजिनाक्षवलयादिभिरच्यमानः देदीप्यमानवपुरीश कृताग्निकार्यः त्वं प्रास्थिता बलिगृहं प्रकृताश्वमेधं गात्रेण भावि महिमोचित गौरवं प्राग् व्यावृण्वतेव धरणीं चलयन्नयासेः छत्रं परोष्मतिरणार्थमिवादधानः दण्डं च दानवजनेष्विवत्सन्निधातुं तान्नर्मदोत्तरतटे हयमेधशालाम् आसेदुषित्वयि रुचा तव रुद्धनेत्रैः भास्वान् किमेष दहनोऽनु सनत्कुमारः योगिनुकोऽयमिति शुक्रमुखैश्चशङ्के आनीतमाशु भृगुभिर्महसाभिभूतैः त्वां रम्यरूपमसुरः
पुलकावृताङ्गः भक्त्या समेत्य सुकृति परिनिज्य पादौ तत्तोयमन्वधृतमूर्धनिं तीर्थतीर्थम् प्रह्लादवंशजतया क्रतुभिर्द्विजेषु विश्वासतोऽनुददिदन् दितिजोऽपि लेभे यत्ते पदाम्बुगिरिशस्य शिरोभिलाल्यम् सत्त्वं विभो कुरु पुरालय पालयेत्थाः इति श्रीमन्नारायणीये वामनावतारवर्णनं नाम 30तमं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते। नारायणाखिल गुरो भगवन्नमस्ते। अथ श्रीमन्नारायणीये 31तमं दशकं बलिदर्भहरणवर्णनम्। प्रीत्या दैत्यस्तवतनुमः प्रेक्षणात् सर्वथापि त्वामाराध्यन्नजितरचयन् नञ्जलिं सञ्जगाद मत्तः किं ते समभिलषितो विप्रसूनो वद त्वं वित्तं भक्तं भवनमवने वापि सर्वं प्रदास्ये तामक्षीणां पलिकिरमुपाकर्ण्य कारुण्यपूर्णोऽप्यस्योत्सेकं शमयितुमना दैत्यवंशं प्रशंसन् भूमिं पादत्रयपरिमितां प्रार्थयामासितत्वं सर्वं देहीति तु निगदिते कस्य हास्य न वा स्यात् विश्वेशं मां त्रिपदमिह याचसे पालिशस्त्वं सर्वां भूमि वृणु किममुनेत्यालपत्वां सदृप्यन् यस्मात्तत्पादृपदपरिपूर्त्यक्ष्मगक्षेपवादान् बन्धं चासावगमदतर्होऽपि गाढो भशान्त्यै पादत्रयायतिनमुदितो विष्टपैर्नाभितुष्येत् इत्युक्तेऽस्मिन् वरद भवते दातु कामे ततोऽयं दैत्यासार्यस्तव खलु परीक्षार्थिनः प्रेरणात्तं मामादेयं हरिरयमिति व्यक्तमेवाबभाषे याचत्ये वै यदि स भगवान् पूर्णकामोऽस्मि सोऽहं दास्याम्येव स्थिरमिति वदन् काव्यशब्दोऽपि दैत्यः विन्ध्यावल्या निजदयितया दत्तपाद्याय तुभ्यं चित्रं चित्रं सकलमपि स प्रार्पयत्तोयपूर्वं निस्सन्देहं दितिकुलपतौ त्वय्यशेषार्पणं तत् व्यातन्वाने मुमुचुर्ऋषयः सामराः पुष्पवर्षं दिव्यरूपं तव च ददितं पश्यतां विश्वभाजाम् उच्चैरुच्चैरवृधदवधीकृत्य विश्वाण्डपाण्डम् त्वत्पादागिरन् निजपदकथं पुण्डरीकोद्भवोऽसौ कुण्डितो ये रसिचत पुनाद्यज्जलौ विश्वलोकान् हर्षोत्कर्षात् सुबहुननृते केच्छरैरुत्सवेऽस्मिन् भेरीन्निघ्नन् भुवनमचरज्जाम्बवान् भक्तिशाली दावद्दैत्यास्त्वनुमतिमृते बद्धुरारब्धयुद्धाः देवोपेतैर्भवतनुचरैः सङ्घद्धा भङ्गमापन् कालात्माय वसति पुरतो यद्वशात् प्राग्जितां सह किवो युद्धैरिति बलिगिरा ते तपातालमापुः
पाशैर्बद्धं पदकपतिना दैत्यमुच्चैरवादीः तार्तीयीकं दिश मम पदं किन्न विश्वेश्वरोऽसि पादं मूर्धनि प्रणय भगवन्नित्यकम्बौ वदन्तं प्रह्लादस्तं स्वयमुपगतो मानयन्नस्तवीत्वां दर्पोचित्यै विहितमखिलं दैत्यसिद्धोऽसि पुण्यैः लोकस्तेस्तु त्रिदिव विजयी वासवत्वं च पश्चात् मत्सायुज्यं भज च पुनरित्यन्वगृह्णा बलिं तं विप्रैः सन्तानितमखवरः पाहि वातालयेश इति श्रीमन्नारायणीये बलिदर्भहरणवर्णनं नाम 31तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ श्रीमन्नारायणीयं 32तमं दशकं मत्स्यावतारवर्णनम् पुरा हयग्रीवमहासुरेण षष्ठान्तरान्दोत्यदकाण्डकल्पे निद्रोन्मुखब्रह्ममुखादृतेषु वेदेष्वदित्सकिलमस्य रूपं सत्यव्रतस्य द्रमिलाधिबद्धुः नदीजले तत्पयतस्तदानीम् कराञ्जलौ सञ्ज्वलिताकृतिस्त्वम् अदृश्यताः कश्चन बालमेनः क्षिप्तञ्जले त्वां चकितौ विलोक्य निन्येम्बुपात्रेण मुनिस्वगेहं स्वल्पैरहोभिः कलशीं च कूपं वापीं सरश्चानसिषे विभो त्वम् योगप्रभावात् भवदाज्ञयैव नीतस्ततस्त्वं मुनिना पयोधिं पृष्टो मुना कल्पदिदृक्षुमेनं सप्ताहमास्वेति वदन्नयासीः प्राप्ते त्वदुक्ते हनिवारिधारा परिप्लुते भूमितले मुनीन्द्रः सप्तर्षिभिः सार्धमपारवारिन् युद्घूर्णमानः शरणय्ययौ त्वाम् धरान्त्वधा देशकरीमवाप्तां नौरूपिणीमारुरुकुस्तदा ते तत्कम्पकम्प्रेषु च तेषु भूयग त्वमम्बुधेराविरभूर्महीयान् झषाकृति योजनलक्षदीर्घां दधानमुच्चैस्तरतेजसं त्वाम् निरीक्ष्य तुष्टा मुनयस्त्वदुक्त्या त्वद्दुङ्गशृङ्गे तरणिं बबन्धुः आकृष्टनौको मुनिमण्डलाय प्रदर्शयन् विश्वजगद्विभागान् संस्तूयमानो नृवरेण तेन ज्ञानं परं चोपदिशन्नचारेः कल्पावधौ सप्तमुनीन् पुरोवत् प्रस्थाप्य सत्यव्रतभूमिपन्तं वैवस्वताख्यम् अनुमादधानः क्रोधाद्धयग्रीवमभिद्रुतो भूः स्वतुङ्गशृङ्गक्षतवक्षसन्तं निपात्य दैत्यन्निगमान् गृहीत्वा विरिञ्चये प्रीतहृदे ददानः प्रभञ्जनागारपते प्रपायाः इति श्रीमन्नारायणीये मत्स्यावतारवर्णनं नाम 32तमं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते